गं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। महागणाधिपतये नमः। ॐ नमश्चण्डिकायै। ॐ श्रीदुर्गायै नमः। अथ सप्तश्लोकी दुर्गा। शिव उवाच। देवि त्वम् भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थम् उपायम् ब्रूहि यत्नतः। देव्युवाच। शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम्। मया तवैव स्नेहेनाप्यम् वा स्तुतिः प्रकाश्यते। ॐ अस्य श्रीदुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः, अनुष्टुप् छन्दः, श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः। श्रीदुर्गा प्रीत्यर्थम् सप्तश्लोकी दुर्गा पाठे विनियोगः। ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभाम् ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते। रोगानशेषानपहंसि तुष्टारुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रिताह्याश्रयताम् प्रयान्ति। सर्वा बाधा प्रशमनम् त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। इति श्रीसप्तश्लोकी दुर्गा सम्पूर्णा। ॐ अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुर्ऋषिः, अनुष्टुप् छन्दः, श्रीमहालक्ष्मीर्देवता, श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जय त्वम् देवि चामुण्डे जय भूतापहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। मधुकैटभविद्रावी विधातृवरदे नमः। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि महिषासुरनिर्नाश विधातृवरदे नमः। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि नरेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वम् त्वाम् चण्डिके व्याधिनाशिनी। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। चण्डिके सततं ये त्वामर्चयन्तीह भक्तितः। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। देहि सौभाग्यमारोग्यम् देहि देवि परम् सुखम्। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। विदेहि द्विषताम् नाशम् विधेहि बलमुच्चकैः। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। विदेहि देवि कल्याणम् विधेहि परमाम् श्रियम्। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। सुरासुरशिरो रत्नानि घृष्टचरणेऽम्बिके। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। विद्यावन्तम् यशस्वन्तम् लक्ष्मीवन्तम् जनम् कुरु। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। कृष्णेन संस्तुते देवी शश्वद्भक्त्या त्वमम्बिके। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। हिमाचलसुतानाथ संस्तुते परमेश्वरि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। इन्द्राणीपति सद्भाव पूजिते परमेश्वरि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। देवि प्रचण्डदोर्दण्ड दैत्यदर्पनिषोदिनि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। देवि भक्तजनोद्दाम दत्तानन्दोदयेऽम्बिके। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। पुत्रान् देहि धनम् देहि सर्वकामाश्च देहि मे। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। पत्नीम् मनोरमान् देहि मनोवृत्तानुसारिणीम्। तारिणीम् दुर्गसंसार सागरस्य कुलोद्भवाम्। इदम् स्तोत्रम् पठित्वा तु महास्तोत्रम् पठेन्नरः। स तु सप्तशती सङ्ख्या वरमाप्नोति सम्पदा। इति श्रीमार्कण्डेयपुराणे अर्गलास्तोत्रम्। अथ चण्डीकवचम्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। श्रीकुलदेवतायै नमः। अविघ्नमस्तु। ॐ नारायणाय नमः। ॐ नारायणरोत्तमाय नमः। ॐ सरस्वती देव्यै नमः। ॐ वेदव्यासाय नमः। अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः, अनष्टुप्छन्दः, चामुण्डा देवता, अङ्गन्यासोक्तमातरो बीजम्, दिग्बन्धदेवतास्तत्त्वम्, श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ यद्गुह्यम् परमल्लोके सर्वरक्षाकरन्द्रणाम् यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमम् विप्र सर्वभूतोपकारकम्। देव्यास्तु कवचम् पुण्यम् तच्छृणुष्व महामुने। प्रथमम् शैलपुत्रीति द्वितीयम् ब्रह्मचारिणी, तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम्, पञ्चमम् स्कन्दमातेति षष्ठम् कात्यायनीति च, सप्तमम् कालरात्रिश्च महागौरीति चाष्टमम्, नवमम् सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तो शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणम् गताः। न तेषाम् जायते किञ्चिदशुभम् रणसङ्कटे नापतन्तस्य पश्यामि शोकदुःखभयम् नहि। यैस्तु भक्त्या श्रुता नूनम् तेषाम् सिद्धिः प्रजायते। प्रेतसंस्था तु चामुण्डा वाराही महिषासना, ऐन्द्री गजसमारूढा वैष्णवी गरुडासना, माहेश्वरी वृषारूढा कौमारी शिखिवाहना, ब्राह्मी हंससमारूढा सर्वाभरणभूषिता, नानाभरणशोभाढ्या नानारत्नोपशोभिताः। दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः। शङ्खम् चक्रम् गदाम् शक्तिम् हलम् च मुसलायुधम्। खेटकम् तोमरम् चैव परशुम् पाशमेव च। कुन्तायुधम् त्रिशूलम् च शार्ङ्गायुधमुत्तमम्। दैत्यानाम् देहनाशाय भक्तानामभयाय च। धारयन्त्यायुधानीत्थम् देवानाम् च हिताय वै। महाबले महोत्साहे महाभयविनाशिनी। त्राहि माम् देवि दुष्प्रेक्षे शत्रूणाम् भयवर्धिनि। प्राच्याम् रक्षतु मामैन्द्रे आग्नेयामग्निदेवता। दक्षिणेव तु वाराही नैरत्याम् खड्गधारिणी। प्रतीच्याम् वारुणी रक्षेद्वायम् व्यामृगवाहिनी। उदीच्याम् रक्ष कौबेरी ईशान्याम् शूलधारिणी। ऊर्ध्वम् ब्रह्माणी मे रक्षेदधस्ताद्वैष्णवी तथा। एवम् दश दिशो रक्षेच्चामुण्डा शववाहना। जया मे अग्रतस्थातो विजयास्थातु पृष्ठतः। अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखाम् मे द्योतिनी रक्षेदुमा मूर्ध्नि व्यवस्थिता। मालाधरी ललाटे च भ्रुवो रक्षेत् यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके। शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी। कपोलोकालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायाम् सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे च मृतकला जिह्वायाम् च सरस्वती। दन्तान् रक्षत कौमारी कण्ठमध्ये तु चण्डिका। घण्टिकाम् चित्रघण्टा च महामाया च तालुके। कामाक्षी च मुखम् रक्षेद्वाचम् मे सर्वमङ्गला। ग्रीवायाम् भद्रकाली च पृष्ठवंशे धनुर्धरे। नीलग्रीवा बहिः कण्ठे नलिकान्दलकूपरी। खड्गधारिण्यभो स्कन्धो बाहू मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तथा। नखाञ्छूलेश्वरी रक्षेत् कुक्षो रक्षेन्नलेश्वरी। स्तनो रक्षेन्महालक्ष्मीर्मनः शोकविनाशिनी। हृदयम् ललिता देवी उदरम् शूलधारिणी। नाभौ च कामिनी रक्षेद्गुह्यम् गुह्येश्वरी तथा। कट्याम् भगवती रक्षेज्जानुनी विन्ध्यवासिनी। भूतनाथा च मेढ्रम् मे ऊरो महिषवाहिनी। जङ्घे महाबला प्रोक्ता सर्वकामप्रदायिनी। गुल्फयोर्नारसिंही च पादौ चामिततेजसी। पादाङ्गुली श्रीर्मे रक्षेत् पादाधस्तलवासिनी। नखान्दंष्ट्राः कराली च केशाश्चैवोर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचम् वागीश्वरी तथा। रक्तमज्जावसामांसान्यस्ति मेधांसि पार्वती। अन्त्राणि कालरात्रिश्च पित्तम् च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखेन खज्वाला अभेद्या सर्वसन्धिषु। शुक्रम् ब्रह्माणि मे रक्षेच्छायाम् क्षत्रेश्वरी तथा। अहङ्कारम् मनोबुद्धिम् रक्ष मे धर्मचारिणी। प्राणापानौ तथा व्यानम् समानो दानमेव च। यशः कीर्तिम् च लक्ष्मीम् च सदा रक्षतु वैष्णवी। गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके। पुत्रान् रक्षेर्महालक्ष्मीर्भार्याम् रक्षतु भैरवी। मार्गम् क्षेमकरी रक्षेद्विजया सर्वतस्थिता। रक्षाहीनम् तु यस्थानम् वर्जितम् कवचेन तु तत्सर्वम् रक्ष मे देवी जयन्ती पापनाशिनी। पदमेकम् न गच्छेत्तु यदीच्छेच्छुभमात्मनः। कवचेनावृतो नित्यम् यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यय्यम् कामयते कामम् तन्तम् प्राप्नोति निश्चितम्। परमैश्वर्यमतुलम् प्राप्स्यते भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदम् तु देव्याः कवचम् देवानामपि दुर्लभम्। यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः। दैवी कला भवेत्तस्य त्रैलोक्येऽप्यपराजितः। जीवेद्वर्षशतम् साग्रमपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः। स्थावरम् जङ्गमम् वापि कृत्रिमम् चापि यद्विजम्। आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः। सहजाः कुलजामालाः शाकिनी डाकिनी तथा। अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते। मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरम् वरम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपे सप्तशतीम् चण्डीम् कृत्वा तु कवचम् पुरा यावद्भूमण्डलम् धत्ते सशैलवनकाननम् तावत्तिष्ठति मेदिन्याम् सन्ततिः पुत्रपौत्रिकी। देहान्ते परमम् स्थानम् यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः। वाराहपुराणे हरिहर ब्रह्म विरचितम् देव्याः कवचम्। अस्य श्रीकीलकस्तोत्रमन्त्रस्य शिवर्षिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विनायस्तु मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततम् जाप्यतत्परः। सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतान्नित्यम् स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्धेत सर्वमुच्चाटनादिकम्। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमाम् हरः कृत्वा निमन्त्रयामास सर्वमेवमिदम् शुभम्। स्तोत्रम् वै चण्डिकायास्तु तच्च गुह्यम् चकारसः समाप्तिर्न च पुण्यस्य ताम् यथा वन्यन्त्रणा। सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः। कृष्णायाम् वा चतुर्दश्यामष्टम्याम् वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थम् रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलाम् विधायैन नित्यम् जपति सुस्फुटम्। स सिद्धः स गणः सोऽपि गन्धर्वो जायते वने न चैवाप्यटतस्तस्य भयम् क्वापि हि जायते। नापमृत्यवशं याति मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नमिदम् प्रारभ्यते बुधैः। सौभाग्याति च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वम् तत्प्रसादेन तेन जाप्यमिदम् शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षस्तूयते सा न किञ्चनैः। भगवत्याः कीलकस्तोत्रम्। ॐ रात्रीति सूक्तस्य कुशिकऋषिः रात्रिर्देवता गायत्री छन्दः श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठादो जपे विनियोगः। ॐ रात्री व्यख्यतायति पुरुत्रा देव्याक्षभिः विश्वा अधिश्रियोजिता पूर्वप्रा अमर्त्या निवतो देव्योद्वता ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसम् देव्यायति अपेदोहादते तमाः सा नो अद्य यस्या भयन्निधेयामन्न विक्ष्महे वृक्षेण वासतिम् वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निःश्येनादश्चिदर्थिनाः यावया वृक्यावृकैयवयस्ते नमोर्मे अथा नः सुतरा भव उपमापेऽपि शक्तमः कृष्णम् व्यक्तमस्थिता उषारुणे वयातया उपातेगा इवाकारम् वृणीष्वदोहितरतिवः रात्रिस्तोमन्न जिज्ञुषे। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। नाकवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् नासूक्तम् नापि ध्यानम् च नान्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत्। अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिरिव पार्वती। मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिध्ये कुञ्जिकास्तोत्रमुत्तमम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ज्वल हं सं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटवहारिण्यै नमस्ते महिषादिनि नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनि। जागतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे। ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जटेः पत्नी वां वीं ॐ वागधीश्वरी क्रां ह्रीं ह्रूं कालिका देवी शां श्रीं शूं मे शुभम् कुरु। हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं ह्रीं धूं ऐं ह्रीं हं शं धियाग्रं धियाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। वां ह्रीं ॐ पार्वती पूर्णा खां ह्रीं हुं खेचरी तथा सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे। इदम् तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितम् रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीना सप्तशतीम् पठे न तस्य जायते सिद्धि शरण्ये रोदनम् यथा। हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राञ्ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे। क्षुत्पिपासामलाम् ज्येष्ठामलक्ष्मीन्नाशयाम्यहम्। अभूतिमसमृद्धिम् च सर्वान्निर्नुद मे गृहात्। गन्धद्वारान् दुराधर्षान् नित्यपुष्टान् गरीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपह्वये श्रियम्। मनसः काममाकूतिम् वाचः सत्यमशीमहि। पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशाः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा। श्रियम् वासय मे कुले मातरम् पद्ममालिनीम्। आपसृजन्त्व स्निग्धानि चिक्लीतवस मे गृहे। निच देवीम् मातरम् श्रियम् वासय मे कुले। आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम्। चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह। आर्द्राम् यः करिणीम् यष्टिम् सुवर्णाम् हेममालिनीम्। सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह। ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम्। यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वान् विन्देयम् पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्। सूक्तम् पञ्चदशर्चम् च श्रीकामः सततम् जपेत्। पद्मानने पद्म ऊरु पद्माक्षि पद्मसम्भवे। तन्मे भजसि पद्माक्षि येन सौख्यम् लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने। धनम् मे जुषताम् देवि सर्वकामांश्च देहि मे। पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी। विश्वप्रिये विष्णुमनोऽनुकूले त्वत्पादपद्मम् मयि सन्निधत्स्व। पुत्रपौत्रधनम् धान्यम् हस्त्यश्वादिगवेरथम्। प्रजानाम् भवसि माता आयुष्मन्तम् करोतु मे। धनमग्निर्धनम् वायुर्धनम् सूर्यो धनम् वसूः। धनमिन्द्रो बृहस्पतिर्वरुणम् धनमस्तु ते। वैनतेय सोमम् पिबतु वृत्रः। सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनाः। न क्रोधो न च मात्सर्यम् न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत्। सरसिजनिलये सरोजहस्ते धवलतराम् शुकगन्धमाल्यशोभे। भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। विष्णुपत्नीम् क्षमाम् देवीम् माधवीम् माधवप्रियाम्। लक्ष्मीम् प्रियसखीम् देवीम् नमाम्यच्युतवल्लभाम्। महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। आनन्दः कर्दमः श्रीदश्चिक्लीत इति विश्रुताः। ऋषयः श्रियः पुत्राश्च श्रीर्देवीर्देवतामताः। ऋणरोगादिदारिद्र्यम् पापक्षुदपमृत्यवः। भयः शोकमनस्तापा नश्यन्तु मम सर्वदा। या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी। गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया। लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः। नित्यम् सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती। श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशौ पाशमभीतिमुद्राम् करैर्वहन्तीम् कमलासनस्थाम् बालार्ककोटिप्रतिभाम् त्रिनेत्राम् भजेऽहमाद्याम् जगदीश्वरीम् ताम्। लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनिताम् लोकैकदीपाम् पुराम्। श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम्। श्रीर्वर्चस्वमायुष्यमारोग्यमाभिधाच्छोभमानम् महीयते। धनम् धान्यम् पशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः। ॐ। मेधाम् मह्यमङ्गीरसो मेधाम् सप्तर्षयो ददुः। मेधामिन्द्रश्चाग्निश्च मेधाम् दाता ददातु ते। मेधाम् देवरुणो राजा मेधाम् देवी सरस्वती। मेधाम् ते अश्विनो देवावाधत्ताम् पुष्कारस्रजा। या मेधाप्सरसो गन्धर्वेषो चयन्मनाः। दैवी या मानुषी मेधा सा मामावीशतादिमाम्। यन्मेनोक्तं तद्रामतां शके यदानुब्रुवे। निशामतं निशामहे महिव्रतं सह व्रतेषो भूयासं ब्रह्मणा सङ्गमेमहि। शरीरं मे विचक्षणं वाङ् मे मधो मद्दुहा। अवृद्धमहमसौ सूर्यो ब्रह्मणानीस्तश्रुतं मे मा प्रहासीः। मेधां देवीं मनसा रेजमानां गन्धर्वदुष्टां गदेनो दुषस्व। मह्यं मेधां वद मह्यं श्रियं वद मेधावी भूयासमदराजरिष्णु। सदा सस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामयाशिषम्। यां मेधां देवगणाः पितरश्चोपासते तया मामद्यमेधयाग्ने मेधाविनं कुरु। मेधाव्या अहं सुमनाः सुप्रतीकः श्रद्धामानाः सत्यमतिः सुषेवाः। महायसा धारयिष्णुप्रवक्ता भूयासामस्मै शरया।